विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्यां ददाति विनयं
विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयादयाति पात्रतां
पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम् विद्यां ददाति विनयं विनयाद् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्